श्री दत्तात्रेय वज्रकवचम श्री दत्त शरणं मम। श्री गणेशाय नमः। श्री दत्तात्रेयाय नमः। ऋषे उवाच कथं संकल्पसिद्धिः स्याद्वेदव्यासकलौ युगे धर्मार्थकाममोक्षाणां साधनं किमुदाहृतम्। व्यास उवाच शृण्वन्तु ऋषयः सर्वे शीघ्रं संकल्पसाधनं सकृदाचारमात्रेण भोगमोक्षोप्रदायकम्। गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभितं दीप्ते दिव्यमहारत्ना हेममण्डपमध्यगम्। रत्नसिंहासनासीनां प्रसन्नं परमेश्वरं मन्दस्मितमुकाम्भोजं शङ्करं प्राह पार्वती। श्रीदेवी उवाच देवदेव महादेव लोकशङ्कर शङ्कर मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नुषः तन्त्रजालन्यनेकानि मया त्वत्तः श्रुतानि वै। इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम् इत्युदीरितमाकन्यः पार्वत्या परमेश्वरः। इत्युदीरितमाकन्यः पार्वत्या परमेश्वरः कारेणामृज्य सन्तोषात् पार्वतीं प्रत्युभाषतः। मयोदानीं त्वया सार्धं वृषमारुह्य गम्यते इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करः ययौ भूमण्डलं दृष्टं गौरीश्चित्राणि दर्शयन् क्वचित् विन्ध्याचलप्रान्ते महारण्ये सुदुर्गमे। पार्वती उवाच किमाश्चर्यमग्रे शम्भो निरीक्ष्यताम्। किमाश्चर्यमग्रे शम्भो निरीक्ष्यताम् इत्युक्तः सततः शम्भुर्दृष्ट्वा प्राह पुराणवित्। श्रीदत्तात्रेय उवाच मामास्ति वज्रकवचं गृहोणेत्या वदन्मुनिं तदेत्यङ्गीकृतावते दलादामुनये मुनि स्ववज्रकवचं प्राह ऋषिश्चन्दापुरःसरं न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः। अस्य श्रीदत्तात्रेयवज्रकवचस्तोत्रमन्त्रस्य किरातरूपी महारुद्रऋषिः अनुष्टुप्छन्दः श्रीदत्तात्रेयदेवता द्रां बीजम् आं शक्तिः क्रौं कीलकम्।